हि यस्य महिमान हिमानमेति सत्वं महेश भगवन् मघवन् खेड्य उत्तिष्ठतिष्ठदमृतैः अमृतैरिवोक्तैः गीतागमैश्च पुरुधा पुरुधामशालिन् भक्तेषु जागृहि मुदा हि मुदारभावम् तल्पम् विधाय स विशेष विशेष हेतो यशेष एष सकलः सकलस्वगीतैः त्वम् जागृहि श्रितपते तपते नमस्ते दृष्ट्वा जनान् विविध कष्टवशान्दयालुः त्रयात्मा बभूव सकलार्तिहरोऽत्र दत्तः अत्रेर्मुनेः सुतपसो विफलम् च दातुम् बुद्ध्यस्व सत्त्वमिहयन् महिमा नियत्तः आयात्यशेष विनुतोऽपि अवगाहनाय दत्तोऽधुनेति सुरसिन्धुरपेक्षते त्वाम् क्षेत्रे तथैव गुरुसंज्ञगयेत्य सिद्धाः तस्तुस्तवाच मननेश विनोदयात् प्राक् सन्ध्यामुपासितुम् अजोऽप्यधुनागमिष्यति आकाङ्क्षते कृतिजन प्रतिवीक्षते त्वाम् कृष्णातटेऽपि नरसिंहसुवाटिकायाम् सारार्थिककृतिजन प्रतिवीक्षते त्वाम् गान्धर्वसंज्ञगपुरे विसुभाविकास्ते ध्यानात्तमत्र भगवान् समुपैष्यतीति मत्वास्तुराचरित संनियरा प्रवाद्या उत्तिष्ठदेव भगवन् नत एव शीघ्रम् खगगणान् सुचिरम् प्रसुप्तान् उत्पादयत्यरुणका अधिरुह्यतूषाः काषाय वस्त्रमपि धानम् अपावृणूद्य अन्ताक्ष्य अग्रजोऽयम् अवलोकयतम् पुरस्तात् शाटीनिभाव्रपटलानि तवेन्द्रकाष्ठा भागम् यतीन्द्ररुरुधुर् गरुडाग्रजोतः अस्माभिरीश विधितो सुदितोऽयमेवम् चन्द्रोऽपि ते मुखरुचिम् चिरगाम् जगारि द्वारेऽर्जुनस्तव च तिष्ठति कार्तवीर्यः प्रह्लादयेश
त्वां द्रष्टु कामयितरे मुनयोऽपि चादुम् उत्तिष्ठ दर्शय निजम् सुमुखम् प्रसीद। एवं प्रबुद्ध इव संस्थवनादभूत् समालाम् कमण्डलुमतो डमरुम् त्रिशूलम् चक्रम् च शङ्खमुपरि स्वगरैर्ददानो नित्यम् स मामवतु भावितवासुदेवः।